पञ्चनवतितमं दशकं 95 ध्यानयोगः। आदौ हैरण्यगर्भीं तनुम् अविकलजीवात्मिकामास्थितस्त्वं जीवत्वं प्राप्य माया गुणगणखचितो वर्तसे विश्वयोने। तत्रोद्वृद्धेन सत्त्वेन तु गुणयुगलं भक्तिभावं गतेन छित्त्वा सत्त्वं च हित्वा पुनरनुपहितो वर्तिता हे त्वमेव। सत्त्वोन्मेषात् कदाचित् खलु विषयरसे दोषबोधेऽपि भूमन् भूयोऽप्येषु प्रवृत्तिः सतमसि रजसि प्रोद्धते दुर्निवारा। चित्तं तावद्गुणाश्च ग्रथितमिह मिथः तानि सर्वाणि रोद्धुं तुर्ये त्वय्येकभक्तिः शरणमिति भवान् हंसरूपी न्यगादीत्। सन्ति श्रेयांसि भूयांस्यपि रुचिभिदया कर्मिणां निर्मितानि क्षुद्रानन्दाश्च सान्ताः बहुविधगतयः कृष्ण तेभ्यो भवेयुः। त्वं चाचख्यातसख्ये ननु महिततमां श्रेयसां भक्तिमेकां त्वद्भक्त्यानन्दतुल्यः खलु विषयजुषां सम्मदः केन वा स्यात्। त्वद्भक्त्या तुष्टबुद्धेः सुखमिह चरतो विच्युताशस्य चाशाः सर्वास्युः सौख्यमय्यः सलिलकुहरगस्येव तोयैकमय्यः। सोऽयं खल्विन्द्रलोकं कमलजभवनं योगसिद्धिश्च हृद्याः नाकाङ्क्ष्यत्येतदास्तां स्वयमनुपतिते मोक्षसौख्येऽप्यनीहः। त्वद्भक्तो बाध्यमानोऽपि च विषयरसैः इन्द्रियाशान्तिहेतोः भक्त्यैवाक्रम्यमाणैः पुनरपि खलु तैः दुर्बलैर्नाभिजय्यः। सप्तार्चिर्दीपितार्चिः दहति किल यथा भूरिदारु प्रपञ्चं त्वद्भक्त्योगे तथैव प्रदहति दुरितं दुर्मदः क्वेन्द्रियाणां। चित्तार्द्रीभावमुच्चैर्वपुषि च पुलकं हर्षबाष्पं च हित्वा चित्तं शुध्येत् कथं वा किमु बहु तपसा विद्यया वीतभक्तेः। त्वद्गाथास्वादसिद्धाञ्जन सततमरीमृज्यमाणोऽयमात्मा चक्षुर्वत्तत्त्वसूक्ष्मं भजति न तु तथाप्यस्तया तर्ककोट्या। ध्यानं ते शीलयेयं समतनुसुखबद्धासनो नासिकाग्र न्यस्ताक्षः पूरकाद्यैः चितपवनपथः चित्तपद्मं त्ववाञ्छम्। ऊर्ध्वाग्रं भावयित्वा रविविधुषिकिनः संविचिन्त्योपरिष्टात् तत्रस्तं भावये त्वां सजलजलधर श्यामलं कोमलाङ्गम्। आनीलश्लक्ष्णकेशं ज्वलितमकरसत्कुण्डलं मन्दहास स्यन्दार्द्रं कौस्तुभश्रीपरिगतवनमालोरुहाराभिरामम्। श्रीवत्साङ्गं सुबाहुं मृदुलसदुदरं काञ्चनच्छायचेलं चारुस्निग्धोरुमम्भोरुहललितपदं भावयेऽहं भवन्तम्। सर्वाङ्गेष्वङ्गरङ्गत्कुतुकमिति
मुहुर्धारयन्नीश चित्तम् तत्राप्येकत्र युञ्जे वदनसरसिजे सुन्दरे मन्दहासे तत्रालीनं तु चेतः परमसुखजिदद्वैतरूपे वितन्वन् अन्यन्नो चिन्तयेयम् मुहुरिति समुपारूढयोगो भवेयम् इत्थं त्वद्ध्यानयोगे सति पुनरणिमाद्यष्टसंसिद्धयस्ताः दूरश्रुत्यादयोऽपि हि अहमहमिखया सम्पतेयुर्मुरारे त्वत्सम्प्राप्तौ विलम्बावहम् अखिलमिदं नाद्रिये कामयेऽहम् त्वामेवानन्दपूर्णम् पवनपुरपते पाहि मां सर्वतापात् सदा सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द श्रीगुरुवायूरप्पा शरणं श्रीहरये नमः।